वन्दे गजेन्द्रवदनं वामाङ्कारूढवल्लभाश्लिष्टं कुङ्कुमपरागशोणं कुवलयिनीजारकोरकापीडं सजयति सुवर्णशैलः सकलजगच्चक्रसङ्घटितमूर्तिः काञ्चननिकुञ्जवाटी कन्दलदमरी प्रपञ्चसङ्गीतः हरिहयनैर्ऋतमारुत हरितामन्तेष्वस्थितं तस्य विनुमस्सानुत्रितयं विधिहरिगौरीसविष्टपाधारं मध्ये पुनर्मनोहर रत्नरुचिस्तबकरञ्जितदिगन्तम् उपरि चतुस्शतयोजनम् उत्तुङ्गशृङ्गपुङ्गवमुपासे तत्र चतुस्शतयोजना परिणाहं देवशिल्पिना रचितं नानासालमनोज्ञं नमाम्यहं नगरमादिविद्यायाः प्रथमं सहस्रपूर्वक षट्शतसङ्ख्याकयोजनं परितः वलयीकृतस्वगात्रं वरणं शरणं प्रजाम्ययोरूपं तस्योत्तरे समीरण योजनदूरे तरङ्गितच्छायः घटयतु मुदं द्वितीयो घण्टास्वनसारनिर्मितः सालः उभयोरन्तरसीमनि उद्दामभ्रमरकूजितोदारम् उपवनमुपास्महे वयम् ऊरीकृतमन्दमारुतस्यन्दम् आलिङ्ग्य भद्रकाळीम् आसीनस्तत्र हरिशिलश्यामां मनसि महाकालो मे विहरतु मधुपानविभ्रमन्नेत्रः तार्तीको वर्णः तस्योत्तरसीं निवातयोजनतः ताम्रेण रचितमूर्तिः तनुतादा चन्द्रतारकं भद्रम्